एकादश तंत्रयुक्तयः शोधवस्तुनिर्माणे सहकुर्वन्ति इति अस्माभिः दृश्यमानमस्ति। तत्र सप्तयुक्तयः दृष्टाः। तत्र सिद्धतारूपेण संशयः अपवादः अनुमतमिति, अनन्तरं मूलकार्यं तन्नाम तत्र शोधप्रश्नस्य समाधानदायक हेतूनाम् अन्वेषणं हेत्वर्थः इति मूलकार्यसूचकयुक्तिः दृष्टा। तदनन्तरम् एकान्तः, नियोगः, उपदेशः इत्येताः अपि तन्त्रयुक्तयः निष्कर्षरूपाः शोधकार्यस्य एवमपि निष्कर्षाः भवितुमर्हन्ति इति दृष्टम्। तस्यां सरणौ अग्रिमा तंत्रयुक्तिः अपवर्गः इति। अपवर्गो नाम कः? अपवर्गस्य नाना अर्थाः भवन्ति, परन्तु तंत्रयुक्तिसन्दर्भे आचार्येण कौटिल्येन अपवर्गतंत्रयुक्तेः निर्वचनमित्थं कृतमस्ति। अभिप्लुतव्यपकर्षणम् अपवर्गः इति। अभिप्लुतव्यपकर्षणं नाम यः नियमः विस्तृतः आसीत् तस्य विस्तारस्य संकोच आपादनम् अपवर्गः इति। यदि कश्चन नियमः क्रियते सः सर्वं वस्तु सावधारणम् अथवा सर्वं वस्तु सामान्यतः सार्वत्रिकं भवति, परन्तु तदनन्तरं परिष्कारः सूच्यते, न अस्मिन् सन्दर्भे इदं न अन्वेति, अयं नियमः न प्रसरति इत्यादि उच्यते। व्यापकस्य व्याप्तिसंकोचनं विशेषेण नियमस्य सः अपवर्गः इत्युच्यते। अस्य उदाहरणं कौटिल्यार्थशास्त्रे एवं प्रदत्तमस्ति। तस्य प्रयोगः एवं कृतः अस्ति। नित्यम् आसन्नम् अरिबलं वासयेत् अन्यत्र अभ्यन्तरकोपशङ्कया इति। नाम कश्चन तत्र नियमः, साधारणनियमः क्रियते, आसन्नम् अरिबलं वासयेत्। सर्वदापि देशस्य सैन्यं कुत्र भवेत् इति चेत् तत्र शत्रुभिः, तत्र शत्रूणां समीपे, नाम बॉर्डर इति उच्यते खलु। सामान्यतः सर्वदापि सैन्यं तत्र सीमा प्रदेशः भवति खलु, तत्रैव भवेत्। नाम यत्र शत्रुपक्षस्यापि सैन्यं तदभिमुखमेव अस्माकम् अस्य राज्ञः सैन्यमपि भवेत्, नित्यं तदेव भवेत्। परन्तु अयमेव अभिप्लुत विचारः, अभिप्लुतः नियमः, सामान्यतः सार्वत्रिकः नियमः, सर्वदा एवमेव कर्तव्यं। सैन्यं नाम कुत्र भवेत्? तत् सीमा प्रदेशपरिरक्षणं कुर्वद् भवेत्। यत्र तत्पक्षीयाः विरोधिपक्षीयाः अपि सञ्चरन्तः भवन्ति, अरिबलसमीपमेव स्वबलमपि स्थापयेत् नित्यं। परन्तु अस्य व्यापकस्य नियमस्य संकोचः क्रियते। कदा? अन्यत्र अभ्यन्तरकोपशङ्कया। नाम यदि तत्र देशस्य अन्तः एव राज्ञः अवस्थानस्य विषये एव यदि कश्चन प्रश्नः उद्भवति, तत्सन्दर्भे स्वस्य बलं राजानं परितः भवेत् इति, न तु सीमप्रदेशे। यदा सिविल डिस्टर्बेंस भवति, यथा सैन्यम् अन्तः आहूयते, अन्यथा सैन्यं सर्वदा अपि सीमप्रदेशे एव भवति। अतः सैन्यस्य सामान्यतः अवस्थितिः अरिबलनिकटे, अरिबलस्य सम्मुखे। परन्तु यदि
अंतः आन्तरिकसमस्या भवति देशस्य तर्हि सैन्यम् अन्तः भवेत्, राज्ञः समीपं भवेत्, देशस्य अन्तः विद्यमानसमस्यानां निवारणार्थं सैन्यस्य विनियोगः करणीयः इति तस्य नियमस्य अपवादः अत्र क्रियते। व्यापकस्य नियमस्य व्याप्तिः संकोच्यते, सः अपवर्गः अपवादः इति उच्यते। एवमेव इदं कौटिल्य अर्थशास्त्रात् उदाहरणं। तत्र वैद्यकीयशास्त्रे तन्नाम सुश्रुतसंहितायामपि किञ्चित् समानम् उदाहरणं भवितुमर्हति। अस्वेद्या विषोपसृष्टाः अन्यत्र कीटविषात् इति उदाहरणम् आचार्येण सुश्रुतेन प्रदर्श्यते। नाम विषोपसृष्टाः नाम येषां शरीरे विषप्रवेशः जातः तेषां चिकित्सा, तेषां विशिष्य स्वेदनचिकित्सा न देया। अस्वेद्याः, स्वेदनं नाम स्वेदोत्पादनं, स्वेदोत्पादनचिकित्सा सर्वात्मना विषस्पृष्टानां न भवेत् इति। अन्यत्र कीटविषात्, किन्तु तस्य व्यापकस्य नियमस्य संकोचः क्रियते। यदि तद् विषं कीटानां विषं तत् शरीरे प्रविष्टं तर्हि स्वेदनचिकित्सा कर्तुं शक्यते इति। सो व्यापकस्य स्वेदननिषेधस्य एकत्र संकोचः क्रियते। कीटविषं चेत् स्वेदनं कर्तुं शक्यते, अन्यत्र सर्वत्रापि विषोपसृष्टौ विषसंस्पर्शे विषप्रवेशे शरीरे तर्हि स्वेदनचिकित्सा न कार्या इति तत्रापि व्यापकस्य नियमस्य संकोचः कर्तव्यः। अतः वैद्यकीयशास्त्रे, राजकीयशास्त्रे मिलिटरी सैन्स् इति उच्यते, तत्सन्दर्भे सर्वत्रापि उत्सर्गः अपवादः इत्येतत् सर्वत्र अन्वेति। तर्हि कश्चन नियमस्य अपवादम् अन्विष्टवांश्चेत् तदपि नूतनः, सोऽपि नूतनः निष्कर्षः एव। यतोहि तस्मिन् क्षेत्रे तद् ज्ञानं वर्धयति। सामान्यतः एवमेव कर्तव्यं सर्वदा सर्वथा इति यदा ज्ञायते, पुनः मदीयेन परीक्षणेन मम शोधकार्ये यदि अस्य नियमस्य अपवादं वा अहम् अन्विष्य प्रसारयामि, सोऽपि नूतनं शोधयोगदानमेव। तस्मात् कारणात् एवमपि निष्कर्षाः नूतनशोधफलितांशरूपेण भवितुमर्हन्ति इति। एतत् सर्वं किं सूचयति इति चेत्, यदि शोधकार्यं कुर्मः, नूतनं कञ्चन नियमम् उपस्थापयितुम् इच्छामः, तस्य अपवादाः भवन्ति वा इति इतोपि सूक्ष्मेक्षिकया द्रष्टव्यम् इति शोधकर्तॄन् स्मारयति इयं युक्तिः। आम्, यथा स्फुरितं किञ्चिदिव पुनः पुनः दर्शनं कृत्वा नियमः क्रियते इति न। यदि कश्चन नियमः शोधस्य एक्स्पेरिमेण्टेशन् तस्य औट्कम् प्रदर्श्यते, तस्य अपवादाः भवितुमर्हन्ति वा, अपवादाः चेत् केषु केषु सन्दर्भेषु अपवादाः भवितुमर्हन्ति इति परीक्ष्य संकलनं कुर्यात् शोधकर्ता। तेन शोधकार्यं परिपूर्णं भवति। शोधवस्तु यत् निष्पादितं तत् समग्रं भवति इति ज्ञातुं शक्नुमः। अनेन च यः कश्चन नियमः क्रियते, इट् हैज़ टू बी टेस्टेड आउट अंडर वेरियस सिचुएशन्स एंड सर्कमस्टेंसेस। यत्किंचित् मया औषधम् आविष्कृतं तर्हि एकस्मै दत्वा द्वित्राणां कृते दत्वा तस्य तत्र उपयोगिता निर्णेतव्या न, अपितु नानावयस्कानां कृते नानाविध स्थितौ विद्यमानानां कृते दत्वा तत्र कथं कार्यं करोति, अत्र कथं कार्यं करोति इत्यादि सर्वं परीक्ष्य यत्किंचित् औषधं सेव्यते अस्माभिः, तर्हि औषधं सर्वेषां कृते एकमेव औषधं वा, केभ्यः तद् दातुं शक्यते, तस्याः एव समस्यायाः निवारणार्थं। शिरोवेदना भवति, सर्वेषां कृते शिरोवेदनायाः एकम् औषधं वा इति चेत् तत्
यदि सर्वेषां कृते इदमेकम् औषधम् इति कथनात् पूर्वं सर्वे इति उच्यन्ते खलु, नाम नानास्तरेषु भवन्ति, तेषु सर्वेष्वपि अस्य प्रयोगः करणीयः, प्रयोगं कृत्वा तत्र परिणामः कः इति परीक्षणीयं, तदनन्तरं निष्कर्षः वक्तव्यः। नैव नाम बहुषु दातुं शक्यते, एतादृशपरिस्थितौ विद्यमानेषु इदम् औषधं न फलति अथवा अस्य विरुद्धं फलमपि कदाचित् सिद्ध्यति इत्यादि अपवादानामपि संग्रहणं शोधकर्तुः कार्यं भवति इति ज्ञातुं शक्यते। एवम् एतत् सर्वं पुनः यथा आरम्भे उक्तं शोधस्य तत्र डिसिप्लिन् कथम् अस्ति, तत्र बौद्धिक शीलं कथं भवेत् शोधकर्तुः, नियम अपवादादि विज्ञानपुरस्सरं सः प्रवर्तेत, स्वस्य नूतन विषयसृष्टिम् अनेन प्रेरितः कुर्यात् इति। एवमेव परीक्षकः अपि, शोधग्रन्थपरीक्षकः अपि नियमाः दृश्यन्ते चेत् शोधग्रन्थे तत्र अपवादाः परिगणिताः वा, नाना संदर्भेषु अस्य नियमस्य एप्लिकेशन् विनियोगः कृतः वा, तस्य फलं किम् इत्यादि विषये तत्र उल्लिखितं वा इति परीक्षेत। अतः एवम् अपवादः इत्यपि तन्त्रयुक्तिः तत्र समीचीन शोधकार्यस्य, समीचीन शोधविषयस्य, समीचीन शोधनिष्कर्षस्य प्रेरिका भवति इति ज्ञातुं शक्यते। अग्रिमा तन्त्रयुक्तिः समुच्चयः इति, अनेन च इति समुच्चयः इति। एतदपि योज्यताम्, एतदपि परिशील्यताम् इति। तत्र उदाहरणमुखेन अस्य विवरणं पश्यामः, अस्याः तन्त्रयुक्तेः प्रयोजनमपि अवगन्तुं शक्नुमः। समुच्चयतन्त्रयुक्तेः तत्र चरकसंहितायाम् उदाहरणं प्रदत्तं, इह खलु वर्णश्च स्वरश्च गन्धश्च रसश्च स्पर्शश्च चक्षुश्च श्रोत्रञ्च घ्राणञ्च रसनञ्च स्पर्शनञ्च सत्त्वञ्च भक्तिश्च शौचञ्च शीलञ्च आचारश्च स्मृतिश्च आकृतिश्च परीक्ष्याणि प्रत्यक्षानुमानोपदेशैः आयुषः प्रमाणावशेषं जिज्ञासमानेन भिषजा इति चरकसंहितायाः एव उदाहरणम् अत्यन्तं स्फुटतया अस्याः युक्तेः अर्थं बोधयति। अग्रे अर्थशास्त्रीय उदाहरणमपि पश्यामः। सरलावगमनार्थं प्रथमं चरकसंहितायाः उदाहरणं स्वीकुर्मः। अत्र वाक्यं किमस्ति इति चेत्, आयुषः प्रमाणावशेषं जिज्ञासमानेन भिषजा। कस्यचित् मनुष्यस्य आयुः कियदवशिष्टम् इति यदि कश्चित् भिषक् ज्ञातुम् इच्छेत् तर्हि कथं सः कुर्यात् इति चेत्, यः रोगी अस्ति तस्य वर्णः, स्वरः, गन्धः, रसः, स्पर्शः, चक्षुः, श्रोत्रं, घ्राणं, रसनं, स्पर्शनं, सत्त्वं, भक्तिः, शौचं, शीलम्, आचारः, स्मृतिः, आकृतिः इति एतेषां बहूनाम् अंशानां परिशीलनं कुर्यात्। सर्वे यावताम् अंशानां योजनं कर्तुं शक्यते, as many factors as a doctor can examine, those many factors have to be brought in, and then he has to make an announcement saying that etavad ayuhu bhavatah avashishtam iti. नाम एतदपि एकं नूतनं तत्र मार्गं सूचयति। तन्नाम एकं सिद्धान्तं साधयितुं कियन्ति सोपानानि अथवा कियताम् अंशानां समावेशः करणीयः इति, यावतां समावेशः कर्तुं शक्य, यावदधिकसमावेशः तावत् फलति इति। कदाचित् केषाञ्चन एव अंशानां परिशीलनं यदि भिषक् कृतवान् स्यात् तर्हि कदाचित् तस्य निष्कर्षः दुष्येत्। तस्मात् आयुषः एतावान् अंशः अवशिष्टः इति कथनात् प्राक्
यावन्तः अंशाः शक्यन्ते तावन्तः सर्वेपि अंशाः समुच्चेतव्याः, योजनीयाः. As many factors as possible they have to be brought in. So to explain any phenomenon, bring in as many factors as possible. Iti शोधकर्तॄणाम् इदम् उत्तमं मार्गदर्शनं भवति. अतः केवलं कानिचन वस्तून्येव उपयुज्य काश्चन सूचनाः एव उपयुज्य निर्णयानुधावनं न कुर्यात्. यावतां हेतूनां यावतां सन्दर्भाणां योजनं कर्तुं शक्यते मन्दं सावधानं सर्वेषामपि समुच्चयं कृत्वा तदनन्तरं स्वस्य निष्कर्षः प्रदर्शनीयः इति अयम् एकः अत्यन्त समीचीनः पद्धतिविषयः तत्र अवबोधः अनया तन्त्रयुक्त्या ज्ञायते. इदमेकम् अयमपि एकः निष्कर्षः भवितुमर्हति. पूर्वम् एतावन्तः अंशाः एव परिशीलिताः, नूतनशोधकर्त्रा मया इतोपि नैके अंशाः तत्र योजिताः येन परीक्षणप्रक्रिया दृढीकृता. पूर्वं कश्चन वैद्यः जनानाम् आयुषः प्रमाणं वदन्नासीत् कैश्चिदेव हेतुभिः. अहं मम शोधकार्ये अत्र प्रसक्तान् अन्यान् अपि हेतून् संयोज्य इमां प्रक्रियां सुदृढां कृतवान् इत्यपि निष्कर्षः नवीनः शोधस्य न्यू औट्पुट्, यूनिक् औट्पुट् कैन बी इन दिस मैनर आल्सो इति. कौटिल्यस्य उदाहरणं तावत् समुच्चयतन्त्रयुक्तेः इत्थं भवति. स्वजातः पितुर्बन्धूनां च दायादः इति. नाम यः पुत्रः स्वस्यैव औरसः पुत्रः सः पितुः अपि बन्धुः, सः पितुर्बन्धूनामपि बन्धुः भवति इति. अयं समुच्चयः बन्धुत्वं नाम कस्यचित् जनस्य कस्यचित् पुत्रस्य बान्धव्यम् इत्यत्र समुच्चयः क्रियते. स्वजातः नाम पितुः औरसः पुत्रः पित्रा सह सम्बद्धः एव, किन्तु सः पितुः दायादैः नाम पितुः बन्धूनामपि सह सम्बद्धः भवति इति. पितुः तद्बन्धूनाञ्च समुच्चयः क्रियते अस्य औरसपुत्रस्य दायादत्वे. किन्तु अत्रैव स्पष्टीक्रियते इदं किमर्थम् उक्तम् इति चेत् कश्चन पुत्रः दत्तरूपेण स्वीक्रियते, तस्य बान्धव्यं येन पित्रा स्वीकृतः सः पुत्रः तेन सह एव दायादत्वं तेन स्वीकृतेन पित्रा सह एव भवति. तस्य पितुः बन्धुभिः सह स्वीकृतपुत्रस्य दायादत्वं न भवति इति स्पष्टीकर्तुं स्वजातः पितुर्बन्धूनां च दायादः इति पितुः तद्बन्धूनां च समुच्चयः क्रियते दायादत्वनिर्णये इति कौटिल्यस्य इदम् उदाहरणं प्रदर्श्यते. अस्याः तन्त्रयुक्तेः इदं फलितं यत् सूक्ष्मविवरणेषु अत्यन्तं सावधानतां वहन् समग्रविचाराणां संग्रहणं कुर्यात्. यावन्तः ये हेतवः दृढीकरणार्थं स्वीकर्तुं शक्यन्ते तावतां समुच्चयः कर्तुं शक्यते, तदा विषयस्य दार्ढ्यं भवति इति. एवमेव अस्यैव अंशस्य शोधकर्ता यः प्रयोगं कृतवान् स्यात् परीक्षकः अपि शोधप्रबन्धे विषयसम्बद्धाः सर्वे पक्षाः सम्यक् स्पृष्टाः वा इति परिशीलयेत्. परीक्षकः सूक्ष्मविवरणेषु अत्यन्तसावधानतां प्रदर्शयन् समग्रः विषयसङ्ग्रहः कृतः न वेति पश्येत्, येन विषयस्य
सम्यक् समग्रञ्च निरूपणं सिद्ध्यति तस्य परीक्षणम् अवश्यमेव अयं कुर्यात् परीक्षकः। एवं शोधनिरीक्षणमपि सम्यक् भवितुमर्हति। अग्रिमा तन्त्रयुक्तिः विकल्पः इति। अनेन वा इति विकल्पः इति। पुनः इदमपि उदाहरणं तत्र इयमपि तन्त्रयुक्तिः उदाहरणमुखेन सम्यक् अवगन्तुं शक्या। कौटिल्यस्य उदाहरणमस्ति पुत्राः दुहितरो वा धर्मिष्ठेषु विवाहेषु जाताः इति वाक्यम्। इदानीं तत्र दायविभागः करणीयः। पितुः सम्पदस्ति, तस्य विभागः सन्तानेषु करणीयः, सम्पद्विभागः करणीयः अस्ति। विशिष्य रिक्थम् इत्यस्य इम्मूवबल् प्रापर्टी इति वदामः। तर्हि केभ्यः दायविभागः, के तत्र भागभाजः भवन्ति इति चेत् पुत्राः दुहितरो वा, तत्र रिक्थम् इत्यस्य नाम पितुः सम्पदि रिक्थम् इत्ययम् अंशः भवति, इम्मूवबल् प्रापर्टी भवति। तस्य विभागः पुत्रेषु वा दुहितृषु वा पुत्रीषु वा दातुं शक्यते। परन्तु कीदृशाः पुत्राः कीदृश्यः दुहितरः इति चेत् धर्मिष्ठेषु विवाहेषु जाताः, धार्मिकविवाहपद्धत्या ये जाताः पुत्राः, याश्च जाताः पुत्र्यः, तासु अस्य विभागः कर्तुं शक्यन्ते, न तु इतरेषु इति। तन्नाम पुत्राः वा पुत्र्यः वा इदं प्राप्तुमर्हन्ति इति विकल्पः। अनेन वा इति पुत्राः एव प्राप्तुमर्हन्ति इति चेत् कस्यचित् अपुत्रस्य सपुत्रीकस्य नाम पुत्री एव वर्तते, तर्हि तस्याः कृते पितुः रिक्थं न भवति वा इति चेत् रिक्थं भवत्येव, तद् दीयते एव। यतोहि दुहितरो वा प्राप्नुयुः इत्युक्तत्वात् अनेन वा इति कार्यं साधनीयम् इति। अयमपि पक्षः अथवा अयमपि पक्षः इति तत्र वैकल्पिकत्वं तत्र सूचयितुं शक्यते। अयमपि शोधस्य निष्कर्षरूपेण भवितुमर्हति इति। अत्रापि भूयो दर्शनम् आवश्यकं। बहून् सन्दर्भान् अवलोक्य पुत्रीषु वा पुत्रेषु वा धर्मिष्ठेषु विवाहजातेषु तत्र दायविभागः भवितुमर्हति इति। अत्र अयं वैकल्पिकः अपि नियमः तत्र शोधनिष्कर्षरूपेण भवितुमर्हति। चरकसंहितातः एकमुदाहरणमपि पश्यामः। सारोदकं वाथ कुशोदकं वा मधुदकं वा त्रिफलारसं वा सोधुं पिबेद्वा निगदं प्रमेहि माध्वीकमग्र्यं चिरसंस्थितं वा इति। अत्र प्रमेहिणाम् अनुपानानि इति। प्रमेही कश्चन अस्ति, प्रमेहरोगग्रस्तः अस्ति, तस्मै किञ्चन औषधं दीयते। औषधस्य अनन्तरम् औषधम् अनु कानिचन पानानि, यत्किञ्चिदेकं पानं सेवनीयं, यत् औषधस्य प्रभावं वर्धयति। किं तदनुपानं प्रमेहिणाम् इति चेत् तत्र नानाविकल्पाः प्रदीयन्ते। सारोदकं भवितुमर्हति, वाटर् बायिल्ड् वित् खदिरा ट्री एक्सेट्रा। कुशोदकं कुशैः सह तत्र क्वथितं जलं, मधुदकं मधुमिश्रितं जलं, त्रिफलारसं, सोधु इति कश्चन तत्र पेयविशेषः, अथवा माध्वीक इत्यपि कश्चन पेयविशेषः। इत्येतेषु अन्यतरत् अनुपानं भवितुमर्हति। एतदपि अनुपानं तन्न लभ्यते चेत् कुशोदकं, तदपि नास्ति चेत् मधुदकम्, अन्यथा त्रिफलारसम्, अन्यथा सोधु, अन्यथा माध्वीक इत्येवम् वैकल्प्यं सूच्यते। अत्रापि भवन्तः पश्यन्तु, शोधकर्तारः द्रष्टुमर्हन्ति
how many options are provided. Ekaikamapi parikshya pramehinam idam anupanam diyate chet tesham औषधस्य वीर्यं वर्धितं भवति इति एकैकमपि पक्षं परीक्ष्य अनेनापि चलति अनेनापि चलति अनेनापि चलति इति नाना विकल्पाः प्रदर्शिताः. एतद् शोधकार्यगाम्भीर्यं प्रदर्शयति. एतावन्ति अनुपानानि परीक्षितानि सर्वाण्यपि युक्तानि अन्यतरत् एतेषु युक्तम् इति यदि कथ्यते तर्हि कियत् तत्र गभीरं शोधकार्यं कृतं स्यात्. औट्पुट् निष्कर्षः तु विकल्पः, परन्तु विकल्पः कथञ्चित् आकाशात् न पतति. एकैकस्यापि विकल्पस्य परीक्षणं कृतं. अस्मिन् सन्दर्भे इदं कार्यं करोति, अतः अनेनापि चलति अनेनापि चलति इति यदि कर्तव्यं सोऽपि अत्यन्तं समीचीन निष्कर्षः शोधनिष्कर्षः भवितुमर्हति. सो दिस् इस् आल्सो ए यूनिक् कांट्रिब्यूशन् टु एनी फील्ड इति तस्य इदं वयम् उदाहरणं द्रष्टुं शक्नुमः. एकस्यैव विषयस्य समाधानाय नानाविकल्पानाम् अन्वेषणपरता यदि अस्ति तर्हि नूतनाः नवनव उन्मेषाः भवन्ति. एकस्याः समस्यायाः समाधानार्थं शास्त्रं च समृद्धं भवति. Very useful contribution can be made. परीक्षकः अपि नानाविकल्पानां समाधानानां च सम्यक् गवेषणं प्रदर्शितमस्ति वा शोधग्रन्थे इति सः निरीक्षणं कर्तुं शक्नुयात्. येन शोधकार्यं हैज़ बीन फुल प्रूफ, विस्तृतशोधकार्यं कृतमस्ति, प्रयोगसमृद्धिः अस्ति इति अवगन्तुं शक्यते. इत्येते अंशाः ततः गृहीतुं शक्याः. इदानीम् अन्तिमा तन्त्रयुक्तिः अस्मिन् प्रकरणे तन्नाम न्यू ओरिजिनल यूस्फुल कंटेंट क्रिएशन इत्यस्मिन् सन्दर्भे इयम् अन्तिमा तन्त्रयुक्तिः भवति ऊह्यम् इति. ऊह्यम् इत्यत्र तस्य निर्वचनम् आचार्यः कौटिल्यः एवं करोति. अनुक्तकरणम् ऊह्यम् इति. तन्नाम अस्यापि पुनः यत् शास्त्रे न उक्तं परन्तु केवलं दिशानिर्देशः दत्तः तस्य तत्तत् संदर्भानुगुणम् अनुष्ठानं क्रियताम् इत्यपि निष्कर्षः दातुं शक्यः. अस्यापि उदाहरणमुखेन विश्लेषणं कुर्मः. सोऽपि समीचीनः निष्कर्षः भवितुमर्हति शोधस्य. किमस्ति? यावद्दाता प्रतिग्रहीता च नोपहतौ स्यातां तथानुशयं कुशलाः कल्पयेयुः इति इदं वाक्यम् उद्ध्रियते. तन्नाम किमस्ति? कश्चन अहं भवते दानं करोमि, भूभागस्य वा कस्यचन वस्तुनः वा गोदानं वा यत्किञ्चित् वस्तु सः प्रतिश्रुतवान् भवते दास्यामि इति सर्वेषां सम्मुखे. कदाचित् विलिख्यापि दत्तवान्, परन्तु किञ्चित् कालानन्तरं दानस्य या प्रतिज्ञा सा यदि न पूर्यते तर्हि सः मह्यम् एतावतीं भूमिं दातुं संकल्पितवान्, प्रतिज्ञातवान्, सर्वेषां सम्मुखे उक्तवांश्च, परन्तु न ददाति अयम् इति एषः गत्वा तत्र अभियोगं कर्तुम् अर्हति न्यायाधीशानां पुरतः. अयं यदि अभियोगः दानस्य दत्तस्य अप्रतिदानं नाम आश्रुतस्य न पालनम्, इदं मया आश्रुतं दीयते इति, परन्तु यदि तत् पालनं न कृतं तर्हि किं कर्तव्यं, तस्य समाधानं कथं कर्तव्यम् इति चेत् तस्य उपायः उच्यते यावद्दाता प्रतिगृहीता च नोपहतौ स्याताम्. अस्य समाधानं कथं करणीयम् इति चेत् अनुशयः कल्पनीयः, नाम सेटल्मेंट करणीयं, समस्यायाः समाधानं करणीयं. कथं करणीयम् इति चेत् दातुः अपि तेन हानिः न भवेत्, ग्रहीतुः अपि हानिः न भवेत्. तन्नाम
अयं दानकर्ता कदाचित् तस्य परिस्थितिः परिवर्तिता स्यात्, अतः दाने तावत् यावद् आश्रितं तावत् दाने समर्थः न जातः स्यात् तस्य वैयक्तिकसमस्या कारणेन। परन्तु सः सर्वेषां सम्मुखे सः प्रतिश्रुतवान्, नाम सामाजिकानां पुरतः लेखनपुरस्सरं वा सः आश्रितवान् अस्ति, तस्य पालनमपि करणीयम्, अन्यथा समाजे अव्यवस्था भवति। तस्मात् दानमेव खलु यत्किञ्चित् दापयितुं शक्यते। नाम अयमपि प्रतीक्षमाणः आसीत्, आम् मया इदं प्राप्यते इति। प्रायः अन्याः व्यवस्थाः एतद् अधीनाः कृतवान् स्यात्, तेन अस्यापि किञ्चित् कष्टं भवति। तस्मात् यथा अस्यापि कष्टनिवृत्तिः भवेत्, यथा तस्यापि तेनापि आश्रितस्य पालनं जायेत, किन्तु समग्रमपि दापनीयमिति नास्ति। 50 एकर् दातुम् आश्रितवान् इति चिन्तयन्तु भूमिं, तर्हि इदानीं परिस्थितिः परिवर्तिता, तस्य किञ्चित् वैयक्तिकहानिः जाता, तर्हि किञ्चिद् वा दापनीयं, येन अस्यापि दातुः अपि हानिः न स्यात्, ग्रहीतुः अपि हानिः स्यात्। तर्हि इदम् ऊह्यम् इति, नाम कियत् इति प्रमाणं नोक्तं, नाम तद् वस्तु बहुविधं भवितुमर्हति। आश्रितं वस्तु गावः वा, भूमिः वा, अन्यविध सम्पद्, नाम कदाचित् सुवर्णरजतादिकं वा, रूप्यादिकं वा, धनं वा स्यात्, तद् वयं ज्ञातुं न शक्नुमः। तस्मात् अत्यन्तं सान्दर्भिकं तत्। तस्मात् परन्तु तत्र पालनीयः सिद्धान्तः कः इति चेत् दातुः अपि हानिः न भवेत्, प्रतिगृहीतुः अपि हानिः न भवेत्, तत्तत् सन्दर्भानुगुणं निर्णेयम् इति अपि कश्चन सन्दर्भानुगुणं निर्णेतुं शक्यते इत्यपि कश्चन तादृशनिष्कर्षः दातुं शक्यते। सर्वत्र इदं न करणीयं परन्तु यत्र एवं निष्कृष्य इदमित्थमिति वक्तुं न शक्यते, इट् हेस् टु बि लेफ्ट् फार् काण्टेक्स्चुवल् इण्टर्प्रिटेशन् इति। सर्वत्रापि क्वांटिफै कर्तुं न शक्येत। वी केनाट् से हौ मच् आफ् अ क्वांटिटी धातुः सकाशात् प्राप्तव्यम् इत्यादि, परन्तु पालनं भवेत्, उभयोः अपि हानिः न भवेत्। तत् तत्रत्याः तत्तत् देशकालस्थाः निर्णयं कुर्युः इति ऊह्य तत्तत् संदर्भे ऊहनं कृत्वा करणीयम् इति। सो अतः एतत् दिस् काइंड ऑफ शोस् द लिमिटेशन आल्सो, नाम सर्व पर्सेंटेज अपि न उच्यते, तत्तत् संदर्भे तद् ऊह्य ज्ञातव्यं, समूह्य ज्ञातव्यम् इति। सो द लिमिटेशन ऑफ दिस स्टडी इज ओनली दिस मच कैन बी टोल्ड, रेस्ट ऑफ इट one has to guess or kind of infer based on this kind of situation iti. This can etat सांदर्भिक निर्णयार्थं कश्चन निष्कर्षः, अयं यः शोधः अस्य इयमेव परिमितिः इति सूचनार्थमपि इयं तन्त्रयुक्तिः भवति। तत्र आयुर्वेदशास्त्रादपि एकम् अत्यन्तं विशिष्टम् उदाहरणम् अनुक्तकरणम् ऊह्यं, नाम अनुक्तं खलु, अस्मिन्नपि उदाहरणे अनुक्तमेव। वाट् पर्सेंटेज सः दापयेत्, किं प्रतिशतं सः प्राप्नुयात् इति न उक्तं, परन्तु उभयोः यथा समाधानं स्यात् तथा कर्तव्यम् इति। अतः अनुक्त विषयाः अपि सन्दर्भानुगुणम् ऊहनीयाः, तत्र समाधानं प्राप्तव्यम् इति। तद् अनुक्तकरणम् इत्यस्य आयुर्वेदस्य उदाहरणम् इदमस्ति। तेभ्यो भिषक् बुद्धिमान् परिसङ्ख्यातमपि यद्यद्द्रव्यम् अयौगिकं मन्येत तत्तद् अपकर्षयेत्। एतद् अत्यन्तं विशिष्टं चरकसंहितायां विमानस्थाने उच्यते। केषाञ्चन रोगाणां कानिचन औषधानि स्टाण्डर्डैज्ड् रूपेण उक्तानि भवन्ति, परन्तु बुद्धिमान् परिसङ्ख्यातमपि यद्यद्द्रव्यम् अयौगिकं मन्येत, परन्तु अयं रोगी
रोगवान् तद् रोगवान् एव तद् रोगार्थम् इदम् औषधं परिसङ्ख्यातं परिगणितम् उक्तमस्ति किन्तु केनचित् कारणेन केनचित् सन्दर्भेण इदम् औषधम् अस्मै रोगिणे अस्मै रोगाय यदि दीयेत तर्हि विरुद्ध बिकास् कोमार्बिडिटीस् इति वयं वदामः मेडिकल् डिसिप्लिन् मध्ये नाम एकः प्रधानरोगः भवति तस्य अन्येपि तत्र उपरोगाः भवितुमर्हन्ति कस्यचन बैक् पेन् भवति तेन सह उदरवेदना अपि भवति शिरोवेदना अपि भवति तज्जनिता सो वेन् देर् आर् अदर् कोमार्बिड् हार्ट् कण्डिशन् भवति कस्यचन तस्यैव ब्लड् प्रेशर् अपि भवितुमर्हति अतः हार्ट् कण्डिशन् कृते यद् औषधं देयं बीपी अस्ति हैपर्टेन्शन् अस्ति इति कारणेन तद् औषधं तथा दातुं न शक्येत तस्मात् ओ शास्त्रे उक्तम् इति एवम् अस्य रोगस्य इदम् औषधम् इति कदाचित् शास्त्रे स्टाण्डर्ड्स् उक्तं स्यात् परन्तु तत्तत् सन्दर्भे ऊहः करणीयः वैद्येन भिषजा बुद्धिमता कदाचित् परिसङ्ख्यातमपि औषधम् अपकर्षयेत् निवारयेत् इति तस्मात् तत्र एवं एतत् समीचीनम् उदाहरणं आयुर्वेदशास्त्रादपि ऊह्य तन्त्रयुक्तिः ग्रन्थे सर्वमपि निबद्धुं न शक्यते कुत्रचित् स्टाण्डर्डैसेशन् कर्तुं शक्यते परिसङ्ख्यानं कर्तुं शक्यते परन्तु परिसङ्ख्यानस्यापि सीमा भवति तत् सीमा तां तत्र सीम्नः उल्लङ्घनं तत्सन्दर्भे बुद्धिमता तत्र परीक्ष्य करणीयम् इति ग्रन्थकारः कथयितुमर्हति नाम सो दिस् रूल् विल् नाट् बैण्ड् कम्प्लीट्लि तस्य उल्लङ्घनमपि भवितुमर्हति यदि परिस्थितिः भिन्ना इति अतः अनुसन्धानसन्दर्भे का सीमा ततः अतिरिच्यापि के विषयाः वर्तन्ते इति सूचनं लिमिटेशन्स् आफ् द स्टडी तत् तत्र ऊह्यतन्त्रयुक्त्या ज्ञातुं शक्यते अत्यन्तसान्दर्भिकाणां सम्भाव्यमानानां विषयाणां परिगणनं कृतम् इति सुनिश्चितं भवति अनुसन्धात्रा एतादृशवचनेन सो अतः तत्तत् सन्दर्भेषु स्वयम् ऊहन्ताम् इत्यपि अनुसन्धाता वक्तुमर्हति तेन तस्य शोधग्रन्थः समग्रः भवति अन्यथा केचन अंशाः अनुक्ताः तिष्ठन्ति खलु इति चेत् ते सर्वेपि सन्दर्भानुगुणम् ऊहनीयाः इति तादृशं वचनं योजनीयं तस्य प्रशिक्षणं शोधकर्तुः प्रददाति इयं तन्त्रयुक्तिः अतः शोधप्रबन्धे ईदृशानि वाक्यानि सन्ति चेत् शोधप्रबन्धस्य स्तरम् एतद् वर्धयति इति शोधग्रन्थपरीक्षकः अपि ऊह्यतन्त्रयुक्तेः प्रयोगं पश्येत् तदनुगुणं मूल्यमापनं कर्तुमर्हति इत्येवं तत्र 11 तन्त्रयुक्तयः नूतनविषयवस्तु अत्यन्तम् उपयोगकर विषयवस्तु सृष्ट्यर्थं या सिद्धता करणीया यच्च मूलं कार्यं कर्तव्यं यादृशाः निष्कर्षाः याश्च परिमितयः भवन्ति अस्य अध्ययनस्य इत्येवं तत्र समग्ररूपरेखाम् एतादृश 11 तन्त्रयुक्तयः संशयप्रभृति ऊह्यान्ताः तन्त्रयुक्तयः अस्मभ्यं प्रयच्छन्ति एवं इतः अग्रे 12 तन्त्रयुक्तयः भवन्ति यैः तत्र यत् विषयवस्तु सृष्टं तत् कथं सम्यग् रूपेण उपस्थापनं तस्य व्यवस्थापनं कर्तुं शक्यते इति एताः 11 तन्त्रयुक्तयः याः पठिताः अस्य विषये कश्चन प्रयोगः कश्चन क्रियाकलापः कर्तुं शक्यते तत्र वार्तापत्रिकाः ओपिनियन् कालम्स् भवन्ति सैन्टिफिक् वैज्ञानिकशोधलेखाः भवन्ति अनन्तरं यस्य कस्यापि शोधक्षेत्रस्य शोधपत्राणि भवन्ति सांस्कृतिक सामाजिकविषयेषु लेखनानि भवन्ति
सर्वेष्वपि एतासु एकादशतन्त्रयुक्तिषु कस्य कस्य प्रयोगः कृतः अस्ति इति परीक्षणं यदि वयं कुर्मः तेन नानाविषयेषु इन् मल्टीडिसिप्लिनरी काण्टेक्स्ट्स् एकादशतन्त्रयुक्तीनां प्रयोगस्य सन्दर्भं वयम् अवगन्तुं शक्नुमः. सो यदा अन्वेषणं कुर्मः क्रमेण स च संस्कारः अपि आत्मसात् कृतः भवति, येन अग्रे वयमपि ताः युक्तीः सम्यक् प्रयोक्तुं शक्नुमः. तेन अस्माकं शोधविषयवस्तु अपि सम्यक् निष्पद्यते इति शम्.